पूर्वश्यां दिशि योगीशः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगंबरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमं करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रिपुत्रः कटिं पातु शक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वश्यां दिशि योगीशः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगंबरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमं करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रिपुत्रः कटिं पातु शक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वश्यां दिशि योगीशः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगंबरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमं करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रिपुत्रः कटिं पातु शक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वश्यां दिशि योगीशः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगंबरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमं
करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वस्यां दिशि योगी सः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनी शेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमम् करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वस्यां दिशि योगी सः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनी शेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमम् करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः पूर्वस्यां दिशि योगी सः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनी शेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमम् करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः
त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः। पूर्वस्यां दिशि योगी सः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमम् करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः। पूर्वस्यां दिशि योगी सः आग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैऋत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदीच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात् विष्णुभक्तस्तु सर्वत्र पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनीशेखरः भ्रूमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमम् करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कक्षयो पातु भयापयः नारायण्यात्मकं पातु वक्षसि स्तनोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रि पुत्रः कटिं पातु सक्थिनी पातु शाश्वतः गुह्यं च मे सदा पातु नग्नवेशधरः परः उरु पातु त्रिकालज्ञो जानुनी पातु शङ्करः जङ्घे मायाजितः पातु पातु गुल्फो स्वयं प्रभुः पादो पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः।